सूत्रमादाय तत्रापि प्रथमसूत्रमादाय अथातो ब्रह्मजिज्ञासा इत्यत्र कश्चन विचारः प्रस्तूयते इदानीं। तत्र सामान्येन अस्य सूत्रस्य अर्थः अस्माभिः उच्यते अतः ब्रह्मजिज्ञासा। तत्र इति तु सूत्रस्य छेदः। अत्र अथ शब्दस्य अस्मिन् सूत्रे कः अर्थः गृह्यते इत्युपरि कश्चन विचारः प्रस्तूयते। तत्र कोशे लिखितमस्ति मङ्गलानन्तरारम्भप्रश्नकार्ष्ण्येष्वतो अथ। नाम अथ शब्दस्य मङ्गलमपि अर्थः वर्तते, आनन्तर्यमपि अर्थः वर्तते, आरम्भार्थकः अपि वर्तते, प्रश्नार्थकः एवञ्च कार्ष्ण्यार्थकः इति प्रसिद्धाः अथ शब्दस्य अर्थाः भवन्ति। तत्र अनेकेषु अर्थेषु मध्ये अस्मिन् सूत्रे अथ शब्देन कः अर्थः ग्राह्यः इत्याकाङ्क्षायां तत्र अस्माकं पूज्यचरणाः भगवत्पादाः लिखन्ति तत्र अथ शब्दः आनन्तर्यार्थः परिगृह्यते नादिकारार्थः। नाम तत्र अनेकेषु अर्थेषु मध्ये अत्र अथ शब्दः नापि मङ्गलार्थः, न आरम्भार्थकः, नापि प्रश्नार्थकः, नापि कार्ष्ण्यार्थकः अथ शब्दः। तर्हि तत्र ब्रह्मणः जिज्ञासा ब्रह्मजिज्ञासा इत्यत्र षष्ठी तत्पुरुषसमासः वर्तते। तथा च अत्र ब्रह्मपदेन कः अर्थः ग्राह्यः, यतोहि लोके ब्रह्मशब्दः नानार्थकः। कश्चन वदति ब्रह्मक्षत्रमिदं, ब्रह्म आयाति, ब्रह्म प्रजापतिः, ब्रह्म स्वयंभूः। तर्हि ब्रह्म आयाति, कः आयाति? ब्राह्मणः। तर्हि ब्रह्मपदेन अत्र ब्राह्मणस्तु जातेः उल्लेखः। ब्रह्म स्वयंभूः, तर्हि ब्रह्मणः ब्रह्मापि उल्लेखः वर्तते, प्रजापतिरपि उल्लेखः। तर्हि अथातो ब्रह्मजिज्ञासा इत्यस्मिन् सूत्रे ब्रह्मपदेन कः अर्थः ग्राह्यः इत्याकाङ्क्षायाम् आचार्यैः उच्यते ब्रह्म च वक्ष्यमाणलक्षणं जन्माद्यस्य यतः इति। नाम वक्ष्यमाणलक्षणं वर्तते। अग्रे आचार्याः लिखन्ति जन्माद्यस्य यतः इदं सूत्रं। नाम जन्माद्यस्य यतः इदम् अनेन सूत्रेण बोधितं यत् तत्त्वं यः अस्य प्रपञ्चस्य जन्मादेः कारणं तदेव अत्र ब्रह्मशब्देन ग्राह्यं, न तु जात्यादिवाचकः अत्र ब्रह्मशब्देन ग्राह्यम्।